गायत्री हृदय ॐ भूः भुवः स्वाहा। ओंकारं श्वेतरूपं च तथा पीतं च लोहितं चक्षुश्चास्य कृतं पापं ओंकारो दहति क्षणात्। तत्कारं श्वेतवर्णं च वसिष्ठादिसदार्चितं ब्रह्महत्या कृतं पापं तत्कारो दहति क्षणात्। सकारं श्वेतवर्णं च केशवेन सदार्चितं गोहत्यादि कृतं पापं सकारो दहति क्षणात्। विकारो लोहितं वर्णं शंकरेण सदार्चितं स्त्रीहत्या जनितं पापं विकारो दहति क्षणात्। तूकारं स्वर्णवर्णं च वासुदेवेन पूजितं लिंगदोषकृतं पापं तूकारो दहति क्षणात्। उरकारं घृतवर्णं च गणेशेन सदार्चितं मद्यपानकृतं पापं उरकारो दहति क्षणात्। रेकारं रक्तवर्णं च श्रीसूर्येण सुपूजितं अगमागमनात् पापं रेकारे दहति क्षणात्। ण्यङ्कारक्षीरवर्णं च पार्वत्या च सदार्चितं अभक्षभक्षणात् पापं ण्यङ्कारो दहति क्षणात्। बकारं केतुवर्णं च ब्रह्मणापि सुपूजितं संसर्गजनितं पापं बकारो दहति क्षणात्। गुरोकार कज्जलाभं च सुराचार्येण पूजितं गुरुनिन्दाकृतं पापं गुरोकारो दहति क्षणात्। देकारं मालतीवर्णं शंकरेण सदार्चितं भ्रातृवधकृतं पापं देकारो दहति क्षणात्। वकारं मधुवर्णं च धरणीधरपूजितं शूद्रान्नभक्षणात् पापं वकारो दहति क्षणात्। स्यकारं श्यामवर्णं च गणेशेन सदार्चितं पशुहत्याकृतं पापं स्यकारो दहति क्षणात्। धीकारं मेघवर्णं च देवताभिः सदार्चितं बुद्धिदोषकृतं पापं धीकारो दहति क्षणात्। मकारं श्यामवर्णं च प्रद्युम्नेन सदार्चितं मिथ्यावादकृतं पापं मकारो दहति क्षणात्। हीकारं तमसं वर्णं मुनीनाम् अपि पूजितं कर्महानिकृतं पापं हीकारो दहति क्षणात्। धीकारं पाण्डुवर्णं च धीमताम् अपि पूजितं प्रतिगृहकृतं पापं धीकारो दहति क्षणात्। योकारं तीलवर्णं च योगिभिश्च सदार्चितं कामेन च कृतं पापं योकारो दहति क्षणात्। योकारं श्यामवर्णं च नीलकण्ठेन पूजितं कुत्सनिन्दाकृतं पापं योकारो दहति क्षणात्। नःकारं श्वेतवर्णं च शंकरेण सदार्चितं पेयपानजं पापं नःकारो दहति क्षणात्। प्रकारं हिङ्गुलीवर्णं मन्मथेन सुपूजितं अन्नदोषकृतं पापं प्रकारो दहति क्षणात्। चोकारं सिन्धुवर्णं च मधुसूदनपूजितं सर्वेन्द्रियकृतं पापं चोकारो दहति क्षणात्। दकारं जम्बुवर्णं च शम्भूनापि सदार्चितं नानादोषकृतं पापं दकारो दहति क्षणात्।
यात्कारं बिम्बवर्णं च शङ्करेण सदार्चितं जन्म जन्म कृतं पापं यात्कारो दहति क्षणात्। इति गायत्री हृदय सम्पूर्णम्।